वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवह्निवासिनीम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं
परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं
कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम् वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभाम् अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनी अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवैनिवासिनीम्